इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य नवदिल्ल्याः कर्तव्यपथे नवनिर्मितं तृतीयं कर्तव्यभवनम् उद्घाटितम्। प्रोक्तं च यत् एतद्धि सर्वकारस्य प्रतिबद्धतायाः आत्मनिर्भर भारतस्य च प्रतीकभूतमस्ति। उत्तराखण्डे मेघविस्फोट प्रभावितस्य उत्तरकाशी जनपदस्य धरालीति क्षेत्रे रक्षोद्धार कार्यं युद्धस्तरे प्रवर्ततेतराम्। ऋतुविज्ञान विभागेन उत्तराखण्डे हिमाचलप्रदेशे उत्तरप्रदेशे केरले च प्रचण्डवृष्टेः सुरक्षा सञ्चेतना प्रख्यापितास्ति। विभिन्नेषु विषयेषु विपक्षिदलानां भृशं कोलाहलस्यानन्तरं लोकसभा राज्यसभा च पूर्णदिवसावधये स्थगितीकृता। अपि च रिजर्व बैंकेन रेपो परिमितिः प्रतिशतं 0.5% एव यथावस्थं स्थापिता। अपि च सकलगृहोत्पाद वृद्धिश्चापि प्रतिशतं 0.5% स्थास्यति इति प्रतिपादितम्। प्रधानमन्त्री श्रीनरेन्द्रमोदी अद्य नवदिल्ल्याः कर्तव्यपथे नवनिर्मितं तृतीयं कर्तव्यभवनम् उदघाटयत्। अस्मिन् उद्घाटनावसरे अमुना तृतीय कर्तव्यभवनस्य निर्माण सम्बद्धा एका प्रदर्शनी चापि अवलोकिता, यस्यां प्रदर्शन्यां भवनस्य आधुनिक विशेषताः प्रदर्शिताः सन्ति। अथ च पर्यावरणीय स्थिरतां सुनिश्चितीकर्तुं निर्मित भवनस्य विविधेषु पक्षेषु प्रकाशः निक्षिप्तः अस्ति। अस्मिन् अवसरे केन्द्रीय आवास पौर विकास विषयाणां मन्त्री मनोहर लालः अपि उपस्थितः आसीत्। अत्रावसरे श्रीमोदी संसद भवन परिसरे एकं पादपरोपणमपि अकरोत्। एकस्मिन् सञ्जालीये आलेखे श्रीमोदी प्रत्यपादयत् यत् कर्तव्यभवनं सर्वकारस्य प्रतिबद्धतायाः प्रजासेवायाः निरन्तर प्रयासानां च प्रतीकभूतमस्ति। एतत् तृतीयं कर्तव्यभवनं सेंट्रल विस्टा इति संसद भवनस्य एव व्यापक परिवर्तनस्य एकम् अंगमस्ति, यस्य उद्देश्यः प्रशासनिक प्रक्रियाणां सुव्यवस्थिततया परिपालनपूर्वकं शासनस्य सक्षमतया प्रवर्तनं वर्तते। श्रीमोदी सायन्तने एकं सार्वजनिकं कार्यक्रममपि सम्बोधयिष्यति। उत्तराखण्डे जनानां रक्षोद्धार कार्यं प्रवर्ततेतराम्। ह्य खीरगंगा नद्यां मेघविस्फोटकारणेन दुरापन्नस्य प्रलयङ्करस्य तोयप्लवस्यानन्तरम् उत्तरकाशी जनपदस्य धरालीति क्षेत्रे युद्धस्तरे रक्षोद्धार कार्यं प्रवर्ततेतराम्। सैन्यबलं, राष्ट्रिय आपदामोचनबलं, राज्य आपदामोचनबलं, जनपद प्रशासनम् अन्यानि च उद्धारबलानि निरन्तरं कार्यरतानि सन्ति। अत्रान्तरे मुख्यमन्त्री पुष्कर सिंह धामी अद्य आपदा प्रभावित क्षेत्राणां जनैः साकं सम्भाषणं कृत्वा तेषां कुशलक्षेमं ज्ञातवान्। सहैव आपदा प्रभावित परिवारेभ्यः सर्वसम्भव सहायता प्रदानमपि आश्वासितवान्। सहैव उत्तरकाशी स्थिते आपदा नियन्त्रण कक्षे जनोद्धार सुरक्षा कार्याणां विस्तृत समीक्षामपि व्यदधात्। असौ तत्र सुरक्षोद्धार कार्येषु नियुक्तैः कार्मिकैः साकमपि सम्भाषणम् आचरितवान्। मुख्यमन्त्री प्रावोचत् यत् राज्य सर्वकारस्य सर्वोच्च प्राथमिकता इदं सुनिश्चितीकरणमस्ति यत् सर्वेभ्यः प्रभावितेभ्यः जनेभ्यः उद्धार साहाय्यं शीघ्रमेव प्राप्तं भवेत्। अथ च शीघ्रातिशीघ्रं सामान्या स्थितिः प्रवर्तिता भवेत्। अनेन प्रशासनं निर्दिष्टमस्ति यत् कश्चिदपि प्रभावितः परिवारः सहायताभिः वञ्चितः न भवेत्। सञ्चारमाध्यमैः समं सम्भाषमाणः मुख्यमन्त्री प्रावोचत् यत् सैन्यबलेन प्रायः 90,100 जनाः उद्धारपूर्वकं सुरक्षितस्थानेषु प्रापिताः सन्ति। श्रूयतां तावत्। जो रेस्क्यू अभियान चल रहा है उसमें जो सबसे बड़ी बाधा आ रही है, सबसे बड़ी चुनौती है, मौसम भी एक बड़ी चुनौती है। सेना के लोगों के साथ मिलकर रेस्क्यू अभियान चलाया जा रहा है। सेना के लोग वहां बढ़ चढ़कर आईटीबीपी, बीआरओ और एनडीआरएफ और हमारे राज्य की एसडीआरएफ, सभी आपदा प्रबंधन, जिला प्रशासन, सभी लोग वहां पर अब पहुंच रहे हैं। और कल जब घटना हुई उस घटना के बाद 190 लोग वहां पर रेस्क्यू किया गया है और वो सभी सुरक्षित हैं। जो हमारे गंगोत्री धाम में तीर्थयात्री हैं उनको भी नेलोंग घाटी की तरफ से निकालने की योजना बन रही है। जल्दी से उनको भी जो है वहां से निकाला जाएगा। अभी सभी प्रबंध कर लिए गए हैं। हमारे सारे अधिकारी अपने अपने मोर्चों पर काम पर बढ़ गए हैं। प्रधानमन्त्री श्रीनरेन्द्रमोदी अपि विधीयमानानां जनोद्धार प्रयासानां विषये मुख्यमन्त्रिणा धामीवर्येण समं दौरभाषिकं सम्भाषणम् आचरितवान्। अथ च केन्द्र सर्वकार पक्षतः सर्वसम्भव सहायता प्रदानमपि आश्वासितवान्।
अत्रान्तरे ऋतुविज्ञान विभागेन आगामि दिनेषु समस्ते राज्ये अनारतम् अतिवृष्टेः अनुमानं कृतमस्ति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ च न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र चापि श्रुतिगम्यो भविष्यति। बिहारे मतदातृसूच्याः SIR इति विशेष गहन पुनरीक्षण अभियानेन सह विभिन्नेषु विषयेषु विपक्षिदलानां तुमुल कोलाहलस्य अनन्तरं लोकसभा राज्यसभा च पूर्णदिवसावधये स्थगितीकृता। द्वितीयवारं स्थगनस्य पश्चात् यदा लोकसभा अपराह्ने 2 वादने समवेता तदा विपक्षिदलसदस्याः उद्घोषान् उच्चारयन्तः SIR इति विशेष गहन पुनरीक्षण अभियाने चर्चायाः याच्यां पूर्वकं मध्ये सदनम् आगताः। संसदीय कार्यमन्त्री किरेन रिजिजुः न्यगदत् यत् SIR इति विषयः सर्वोच्च न्यायालये विचाराधीनो वर्तते। अत्रान्तरे सदने चर्चा नैव जातम्। कोलाहलस्य मध्ये सदने जलपोतपत्तन जलमार्ग मन्त्रिणा सर्वानन्द सोनोवाल वर्येण प्रस्तुतैः संशोधनैः साकं 24-2000 मर्चेण्ट् शिपिंग विधेयकं पारितम्। निरन्तरं विपक्षिणां कोलाहलस्य कारणेन पीठासीनेन अधिकारिणा सदनस्य कार्यजातं दिवसावधये स्थगितम्। अतः पूर्वं यदा लोकसभा प्रथम स्थगनस्य पश्चात् मध्याह्ने 12 वादने पुनः समवेता तदा केन्द्रीय वित्तमन्त्री निर्मला सीतारामन् प्रवर्तमान वर्षार्थं मणिपुर राज्यस्य अनुमानित प्राप्तीनां व्ययानां च विवरणं प्रास्तौत्। राज्यसभायामपि तादृशमेव दृश्यं दृष्टिपथम् आयातम्, येन मध्ये कोलाहलं सभापतिना सदनस्य कार्यजातं दिवसावधये स्थगितम्। भारतीय रिजर्व बैंकम् इत्यस्य मौद्रिक नीति समित्या अद्य रेपो इति परिमितिः 0.5% एव यथावस्थं स्थापयितुं निर्णयः कृतः। अस्माकं वार्ताहरः उक्तवान् यत् सकल गृहोत्पाद मितेः पूर्वानुमानं 0.5% स्थापितमस्ति। रिजर्व बैंक इत्यस्य गवर्नर इति अधिशासिना संजय मल्होत्रा इत्यनेन उक्तं यत् स्थायि निक्षेप परिमितिः 0.25% अथ च सीमान्त स्थायि सौविध्य परिमितिः बैंक परिमितिः च 5.7% स्थास्यति। भारतीय आयातेषु अमेरिकीय टैरिफ इति शुल्कस्य प्रवर्तनेन साकमपि RBI अधिकोषेण ऐषमो GDP उत्पाद वृद्धि परिमितेः अनुमानं 0.5% कृतमस्ति। ऐषमो मुद्रास्फीतिः 0.1% स्थास्यति इति अनुमान्यते। Considering all these factors, CPI inflation for the current year 2025-26 is now projected at 3.1%. This is down from 3.7% that we had earlier projected in June, with Q2 at 2.1%, Q3 at 3.1%, and Q4 at 4.4%. CPI inflation for Q1 next year 2026-27 is projected at 4.9%. भारतीय ऋतुविज्ञान विभागेन उत्तराखण्डे अद्य अतिवृष्टेः रेड अलर्ट इति रक्तसञ्चेतना प्रसारितास्ति। ऋतुविज्ञान विभागेन हिमाचल प्रदेशे अतीव प्रचण्ड वृष्टिः भविष्यति इति पूर्वानुमानं कृतम्। तत्रैव उत्तर प्रदेशे अतीव प्रचण्ड वृष्ट्याः सम्भावनायाः कारणेन सुरक्षादृशा नारंग सञ्चेतना प्रसारितास्ति। आकाशवाण्या सह वार्तालापं कुर्वन् विभागस्य वरिष्ठः वैज्ञानिकः RK जेनामणिः अवदत् यत् अद्य केरल, उत्तर प्रदेश, कर्णाटक, गोवा, मध्य महाराष्ट्रेषु अपि अत्यधिक प्रचण्ड वृष्टेः मध्ये दृशं सुरक्षादृशा नारंग सञ्चेतना प्रसारितास्ति। In Uttarakhand, if we talk about the current condition, the heavy rainfall still continuing, and we have highest rainfall recorded in Haridwar at morning 08:30 during past 24 hours. In North Kerala, coastal Karnataka, south interior Karnataka, Goa area is receiving fresh heavy rainfall spell today. For the northeast India, there will be increase of the rainfall activity, and we have given the fresh heavy rainfall spell likely mainly 8 to 10 actually covering Assam, Meghalaya, and for the Nagaland, Manipur, Mizoram, Tripura, and Bihar. इति वार्ताः।